अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। विश्वस्मिन्नपि पाकिस्तानस्य वास्तविकतां समक्षमानेतुं सप्तानां सर्वदलीय प्रतिनिधिमण्डलीय सदस्यानां घोषणा। सांसदानां राजदूतानां च दलानि चतुःपञ्चवा देशान् गमिष्यन्ति। गृहमन्त्रिणः अमितशाहस्य गुजरातप्रवासस्य द्वितीयं दिनमद्य। अहमदाबादनगरे त्रिवार्णिकी ध्वजयात्रायाम् असौ भवेत् सम्मिलितः। सहकारितामहासम्मेलनं समेत्य अनेकेषु कार्यक्रमेषु कुर्यात् सहभागिताम्। भारतेन बाङ्ग्लादेशार्थं कृतः कठोरपदक्षेपः। वस्त्रखाद्यसामग्रीः समेत्य अनेकेषां वस्तूनाम् आयातार्थं निर्धारितः भूमार्गः भारतेन प्रतिबद्धः। संयुक्तराज्यामेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ रशा यूक्रेनयोः संघर्षम् अवरोधयितुं पुतिन जेलेन्स्की इत्येताभ्यां सह कुर्यात् दूरभाषिकं संवादं। व्यापारविषयिणी अपि भवितुमर्हति चर्चा। विश्वस्मिन्नपि अद्य आचर्यमाणः अन्ताराष्ट्रियः सङ्ग्रहालयदिवसः। देशस्य सर्वेषु भारतीयपुरातत्त्वस्मारकेषु सङ्ग्रहालयेषु च अद्य प्रवेशः भवेत् निःशुल्कः। अथ वार्ताः विस्तरेण। सिन्दूराभियानस्य सफलतायाः समनन्तरं प्रशासनम् आतङ्कविरोधे पाकिस्तानप्रशासनस्य कार्यजातं सर्वसमक्षम् उपस्थापयिष्यति। एतदर्थं विभिन्नानां राजनीतिकदलीयसदस्यानां प्रतिनिधिमण्डलं संयुक्तराज्यामेरिका, ब्रिटेन्, संयुक्तारबामीरात् सन्निभानां देशानां यात्रां करिष्यति। अत्रान्तरे सांसदाः सिन्दूराभियानस्य सफलताम् अथ आतङ्कवादविषयमालक्ष्य जगति चर्चां करिष्यन्ति। बैजयन्त पंडा इत्येतस्य नेतृत्वे निशिकान्त दुबे इत्यनेन समं सांसदानां प्रतिनिधिमण्डलं सऊदी अरब, कुवैत, बहरीन, अल्जीरिया देशानां यात्रामुद्दिश्य गमिष्यति। तत्रैव पूर्वकेन्द्रीयमन्त्रिणः अथ भाजपा इत्येतस्य दलस्य सांसदस्य रविशङ्करप्रसादस्य नेतृत्वे प्रतिनिधिमण्डलं ब्रिटेन्, फ्रान्स्, जर्मनी, यूरोपीयसङ्घ, इटली, डेन्मार्क देशानां यात्रां करिष्यति। तावत् जेडीयू सांसदस्य नेतृत्वे प्रतिनिधिमण्डलम् इंडोनेशिया, मलेशिया, कोरिया गणराज्य, जापान, सिंगापुर यात्रां समाचरिष्यति। तथैव अन्येषां देशानां यात्रायै अपि प्रतिनिधिमण्डलानि उद्घोषितं गतानि सन्ति। तावत् यूबीटी इति शिवसेना सांसदपदासीना प्रियंका चतुर्वेदी पश्चिमवर्ती यूरोपे प्रवर्तमानस्य सर्वदलीय प्रतिनिधिमण्डलस्य सदस्यत्वेन सहभागितामालक्ष्य प्रसन्नतां प्रकटितवती। अत्रान्तरे प्रधानमन्त्रिणः नरेन्द्रमोदिनः विदेशमन्त्रिणः एस जयशङ्करस्य, उद्धव ठाकरे, आदित्य ठाकरे सन्निभानाम् अनेकेषां वरिष्ठनेतॄणाम् आभारम् असौ अभिव्यक्तवती। प्रियंका चतुर्वेदी उक्तवती यत् आतङ्कवादस्य समेधनाय पाकिस्तानस्य दृष्टिं वैश्विकस्तरे समानेतुम् एषः अस्माकं संयुक्तप्रयासः अस्ति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः ह्यः प्रभृति द्विदिवसीय गुजरात प्रवासे अस्ति। प्रवासक्रमे असौ अद्य अहमदाबादनगरे त्रिवार्णिकी ध्वजयात्रायां सम्मिलितः भवेत्। सहैव तत्र सहकारितामहासम्मेलनं समेत्य अनेकेषु कार्यक्रमेषु अपि असौ सहभागं कुर्यात्। तावत् गतदिने अमित शाहः गुजरात राज्यस्य गान्धीनगरे विभिन्नेषु कार्यक्रमेषु सहभागितां कृतवान्। अथ 8,700 कोटिरूप्यकाणां विभिन्नानां विकासकार्याणाम् उद्घाटनं शिलान्यासं च कृतवान्। कार्यक्रमस्य अवधौ गृहमन्त्री सिन्दूराभियानस्य सफलतायै प्रधानमन्त्रिणः नेतृत्वं प्रशस्तवान्। असौ उक्तवान् यत् प्रधानमन्त्री देशसुरक्षाम् इतोपि दृढां कृतवान् इति। गृहमन्त्री अमितशाहः तत्रैव उक्तवान् यत् पाकिस्तानदेशः सर्वदा परमाण्वाक्रमणपरं भयं प्रदर्शयति। परं भारतीयसेनाभिः कठोरमुत्तरं प्रदाय इदम् अधिविश्वम् उद्घुष्टं यत् भारतं कस्मादपि न बिभेति। असौ उक्तवान् यत् समग्रं विश्वम् अद्यत्वे प्रधानमन्त्रिणः मोदिनः दृढेच्छाशक्तिं प्रशंसति इति। पहली बार आजादी के बाद भारत की सेना ने 100 किलोमीटर अंदर जाकर पाकिस्तानी कैंप्स, आतंकवादियों के कैंप्स को ध्वस्त करने का काम किया।
और जो डराते थे कि हमारे पास एटम बम है, उनको लगता था उनकी धमकियों से डर जाएंगे, परंतु ऐसा नहीं हुआ। हमारे वायुसेना, थल सेना, जल सेना, तीनों सेनाओं ने ईंट का जवाब पत्थर से देने का काम किया। और मित्रों, आज पूरी दुनिया हमारी सेनाओं की मारक क्षमता की सटीकता, हमारी सेना के संयम और हमारे प्रधानमंत्री नरेंद्र मोदी जी की दृढ़ राजनीतिक इच्छा शक्ति की पूरी पूरी प्रशंसा आज पूरी दुनिया कर। असम मेघालय त्रिपुरा राज्येषु सम्बद्धमार्गतः कथमपि बाङ्ग्लादेशीयवस्तूनाम् आयातनिर्याते पूर्णतया प्रतिबन्धः प्रवर्तितः अस्ति। साम्प्रतं केवलं मुम्बै कोलकाता जलीयमार्गतः एव बाङ्ग्लादेशीयवस्तूनाम् आयातानुमतिः अस्ति इति निर्णयः कृतं गतः। भारतप्रशासनेन एषः निर्णयः आत्मनिर्भरभारताभियानं संवर्धयितुं कृतः अस्ति। तावत् उक्तनिर्णयेन बाङ्ग्लादेशतः आयातितवस्तुभ्यः पूर्वोत्तरभारतस्य आपणे स्थानं नैव प्रदास्यते। अवधेयं यत् सद्यः एव चीनदेशे प्रकाशिते भाषणे बाङ्ग्लादेशस्य मुख्यपरामर्शदः मोहम्मद यूनुस इत्येषः भारतस्य पूर्वोत्तरराज्यानि तादृक्क्षेत्राणि प्रतिपादितवान् आसीत् येषां समुद्रं यावत् सम्बन्धं नैव अस्ति। ततः परं कूटनीतिकसङ्घर्षस्थितिः समुत्पन्ना आसीत्। इसरो इति भारतीयान्तरिक्षानुसन्धानसङ्घटनेन भारतस्य एकाधिकैकशतक्रमम् अभियानम् अनुष्ठितम्। PSLV इति प्रक्षेपणास्त्रेण पृथिव्याः अवलोकनोपग्रहस्य प्रक्षेपणं जातं, परं तृतीयचरणे तावत् एतत् सफलतां न गतम्। PSLV C61 इत्येतत् प्रक्षेपणं तावत् कतिपयनिमेषेभ्यः पूर्वं श्रीहरिकोटास्थितात् अन्तरिक्षकेन्द्रात् अभवत्। प्रक्षेपणं तावत् प्रातः 1:09 निर्धारितमासीत्। इसरो संघटनस्य एतत् एकाधिकैकशततमम् अभियानम् आसीत्। PSLV C61 पोलर सैटेलाइट इति प्रक्षेपकवाहनस्य तावत् 63तमं डयनम् एतत् आसीत्। PSLV इत्येतत् स्वीयाभियाने पृथिव्याः अवलोकनोपग्रहम् EOS-09 इत्येतत् नयति स्म, परमेतस्मिन् वारम् एतत् प्रक्षेपणं सफलतां न गतम्। प्रायोजितं वामपन्थविमर्शं जनानां समक्षमानेतुम् एकः ग्रन्थः अनतिचिरं प्रकाशितं गतः। वामपन्थी दीमक इत्याख्यः अस्ति एषः ग्रन्थः। ग्रन्थस्य अस्य लोकार्पणं ह्यः दिल्ल्याम् अभवत्। हिन्द्याङ्ग्लभाषाभ्यां लिखितस्य एतस्य ग्रन्थस्य लेखकः अभिजित् जोगः अस्ति। 2 वर्षं यावत् अनुसन्धानं कृत्वा असौ ग्रन्थमेतत् रचितवान्। भाजपादलीयः नेता सुनील देवधरः एतस्मिन् अवसरे उक्तवान् यत् वर्तमानकाले पश्चिमबङ्गालराज्ये यं प्रारूपं वामपन्थिनः स्वीकुर्वन्ति तमेव प्रारूपं ममता बनर्जी अनुसरति। तत्रैव भाजपानेता सुधांशुः त्रिवेदी उक्तवान् यत् भारते वामपन्थेन शासितराज्यानाम् इतिहासः रक्तरञ्जितः अवर्तत, अतः वामपन्थीभ्यः उदारकथनं विरोधाभासः एव भवेत्। वामपन्थवादिनः आक्षेपन् असौ कथितवान् यत् एतैः भारतीय इतिहासस्य मिथ्या प्रस्तुतिः कृता इति। ये जो टर्माइट की बात की गई, टर्माइट क्या होता है? दिखने में तो लगता है कि ये लकड़ी बहुत अच्छी है, अंदर से वो खोखली हो रही होती है। मगर इसकी शुरुआत कहाँ से होती है? एक छलावरण से होती है। वो छलावरण डेफिनेशन से ही शुरू हो जाता है। आप सबने वर्ड सुना होगा लेफ्ट लिबरल। एक कम्युनिस्ट कंट्री बताइए जो लिबरल हो। यहां तक कि लोकतंत्र प्रक्रिया के द्वारा भी जो लोग सत्ता में आ जाते हैं, केरल, वेस्ट बंगाल और त्रिपुरा, 3 राज्यों में कम्युनिस्टों को सत्ता का मौका मिला। राजनैतिक हत्याएं इन्हीं राज्यों में। दिल्ली स्थितस्य पहाड़गंज क्षेत्रस्य नबी करीम इत्यत्र निर्माणाधीन भवनस्य ध्वंसनेन 3 जनाः मृताः जाताः, अनेके जनाः च तत्र निरुद्धाः सन्ति इति आशंका अस्ति। अवधेयं यत् एकस्मिन् निर्माणाधीने भवने कार्यावधौ भित्तिः पतिता, येन एषा दुर्घटना संवृत्ता। घटनायाः अनन्तरं साहाय्योद्धारकार्याय राष्ट्रियापत्प्रतीकारबलस्य एकः समूहः घटनास्थलं सम्प्राप्य साहाय्योद्धारकार्यं समाचरति। तावत् अधिकारिभिः भवनध्वंसनस्य कारणानाम् अन्वीक्षणं समारब्धमस्ति। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः यूक्रेन देशे युद्धावसानमालक्ष्य चर्चायै
रष्या देशस्य राष्ट्रपतिना यूक्रेन देशस्य राष्ट्रपतिना अथ नाटो इत्येतस्य समूहस्य नेतृभिः समं दूरभाषीयं संवादं करिष्यति इति घोषणाम् असौ कृतवान्। राष्ट्रपतिः ट्रम्प इत्येषः कथितवान् यत् रष्या देशस्य राष्ट्रपतिना पुतिन इत्यनेन समं वार्ताप्रसङ्गे यूक्रेन देशे रक्तपातावरोधम् उद्दिश्य वार्ता भविष्यति। ध्येयं यत् शनिवासरे एकस्मिन् सामाजिके सञ्जालपटले संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः उत्पादकदिनस्य युद्धविरामस्य अथ हिंसावसानस्य आशां प्रकटितवान्। तत्रैव रष्यादेशस्य प्रवक्ता दिमित्री पेस्कोव इत्येषः दूरभाषमाध्यमेन उक्तसंवादसज्जतायाः पुष्टिं कृतवान्। ध्येयं यत् स्वीये पश्चिमैशियायात्रान्ते राष्ट्रपतिः ट्रम्प इत्येषः कथितवान् यत् यावत् असौ राष्ट्रपतिना पुतिन इत्यनेन समं साक्षात् संवादं नैव करोति तावत् प्रवर्तमानाः कूटनीतिकप्रयासाः सफलाः नैव भवितुं शक्नुवन्ति इति। इस्राएल हमास इत्येताभ्यां गाजा इत्यत्र प्रवर्तमानं युद्धावसानमुद्दिश्य पुनः वार्ता समारब्धा। कतर संयुक्तराज्य अमेरिका देशयोः च मध्यस्थतायां गतदिने दोहा स्थले वार्ता समारब्धा इति हमास समूहस्य वरिष्ठाधिकारी महमूद मर्दावी इत्येषः प्रतिपादितवान्। तावत् इस्राएल देशस्य रक्षामन्त्री उक्तवान् यत् इस्राएल देशस्य नवं सैन्याभियानं तावत् प्रवर्तयिष्यते यावत् एतस्य उद्देश्यानि नैव पूरितानि भवन्ति। एतन्मध्ये गाजा स्थलम् आलक्ष्य इस्राएल देशेन वायवीयम् आक्रमणं तीव्रं कृतं यत्र 300 जनाः व्रणिताः सूच्यन्ते। अद्य अन्ताराष्ट्रियः सङ्ग्रहालयदिवसः अस्ति। विश्वस्मिन्नपि विश्वे अद्य एषः अन्ताराष्ट्रियः सङ्ग्रहालयदिवसः आचर्यते। तावत् एतद्दिनं निध्याय भारतीयपुरातत्त्वसर्वेक्षणेन घोषणा कृता यत् अद्य देशस्य सर्वेषु भारतीयपुरातत्त्वस्मारकेषु सङ्ग्रहालयेषु च प्रवेशः निःशुल्कः भवेत्। अवधेयं यत् गतशताब्दस्य 83तमे वर्षे मे मासस्य 18 दिनाङ्के संयुक्तराष्ट्रेण सङ्ग्रहालयस्य विशेषतां महत्त्वं च प्रसारयितुम् अन्ताराष्ट्रियसङ्ग्रहालयदिवसस्य आयोजनस्य निर्णयः स्वीकृतः आसीत्। प्रियाः वार्तावलीवीक्षकाः, वार्तावल्याः अभिनवाङ्कस्य पुनः प्रसारणम् अद्य प्रातः 7:30 DD न्यूज़ वाहिन्या एव भविष्यति। तावत् पश्यन्तु तस्य एव लघुप्रचारचलच्चित्रम् एतत्। शरीरमुपशाम्यति उपनिषद भी लेकर जाते हैं जब हज करने जाते हैं। तो ये प्रश्न कि भारतीय ग्रंथों के प्रति या भारतीयता के प्रति कैसे रुचि उत्पन्न हुई, ये तो मेरा प्रारब्ध है। भज गोविंदम भज गोविंदम गोविंदम भज। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।